शान्तिः शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं न त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोधारमवशिष्यम् पुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोद्धात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वा राजते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयाधीनः त्वं देहत्रयाधीनः त्वं कालत्रयाधीनः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः वायुयोगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु वरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं कारेण रुद्धम् एतत्तममनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादस्सन्धानम् सगुम्भिका सन्धिः सैषा गणेशविद्या गणकर्षिः गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं वाशलं गुरुधारिणं तदं च वरदं हस्तैर्विभ्राणं मोचगद्भरम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धारुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं रक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायतिनो नित्यं स योगी योगिनां वरः नमो राजपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदरारीकरुन्दार शिवसुदार श्रीवरदमूर्तये नमो नमः।